हरि ओं छात्राः, दूरदर्शनद्वारा विद्यागमपाठनार्थं सर्वेषां हार्दं स्वागतम्। इदानीं वयं प्रार्थनया आरम्भं कुर्मः। भारतीयाः वयं प्रार्थनां विना किमपि कार्यं न करवाम। प्रार्थनया मनसि शान्तिः मिलति। अतः प्रतिदिनं प्रार्थनां कुर्मः। अहम् इदानीम् एकं प्रार्थनां वदामि। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये। अस्तु छात्राः, विघ्ननिवारकं प्रार्थनां कृत्वा अग्रे गच्छामः। इदानीं भवन्तः संख्यां जानन्ति। नवछात्राः, गणितक्षेत्रे अस्माकं भारतीयानां योगदानं शून्यमस्ति। शून्यम् इत्युक्ते किमपि नास्ति इति अर्थः न। शून्यम् इत्युक्ते पूर्णम् इति अर्थः। भवन्तः श्रुतवन्तः, पूर्णमिदं पूर्णमदं पूर्णात् पूर्णमुदच्छते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। अतः संख्या भाषाप्रयोगे संख्या शब्दानां स्थानं प्रमुखम्। ये च शब्दाः संख्यां वदन्ति ते संख्यावाचकाः। भवन्तः जानन्ति नवछात्राः, संख्यां 1 2 3 1 2 3 तदेव संस्कृते कथं वदामः इति अहं पाठयामि। 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 एवमेव 16 17 18 19 20 शतपर्यन्तम् एवमेव वक्तुं शक्यते। इदानीं वयं किं कुर्मः? 15 पर्यन्तम् अहं पाठितवती। इदानीं पुनः 10 20 20 इत्युक्ते 21 22 तथैव वक्तुं शक्यते। 30 40 50 60 70 80 90 100 पर्यन्तं वयं ज्ञातवन्तः। इत्युक्ते 20 इत्युक्ते 21 22 30 इत्युक्ते 31 32 33 एवमेव अभ्यासं कुर्वन्तु छात्राः। पुस्तके पाठ्यपुस्तके अस्ति, दृष्ट्वा अभ्यासं कुर्वन्तु। संख्येयवाचकाः। इदानीं पठितं संख्यावाचकाः, इदानीं संख्येयवाचकाः। ये च संख्यावाचकाः कमपि वस्तुविशेषं वदन्ति ते संख्येयवाचकाः। एते 3 लिङ्गेषु भवन्ति। इत्युक्ते इदानीं बालकः पुल्लिङ्गमस्ति। वयम् एकं बालकम् इति वक्तुं न शक्यते। 1 2 3 नपुंसकलिङ्गे अस्ति, परन्तु बालकः अस्ति चेत् एकं बालकं वक्तुं न शक्यते। कथं वदामः? पश्यामः छात्राः। एकः बालकः, एका बालिका, बालिका स्त्रीलिङ्गं, पुष्पं नपुंसकलिङ्गम्, एकं पुष्पम्, एकः वृक्षः, स्थालिका स्त्रीलिङ्गमस्ति, एका स्थालिका, फलं नपुंसकलिङ्गे अस्ति, एकं फलं। ज्ञातः न वा? एकशब्दस्य एकः एका एकं। 2 कथं वक्तुं शक्यते? पश्यतु, 2 बालकौ, रामः रामौ रामाः इति वदन्ति न वा? तथैव बालकः बालकौ। कथं वदामः? 2 बालकौ, बालिके स्त्रीलिङ्गे अस्ति, 2 बालिके, पुष्पं नपुंसकलिङ्गे अस्ति, 2 पुष्पे। इदानीं 2 वृक्षौ इति वदामः, परन्तु सुलभतया वक्तुं
वृक्षद्वयं स्थालिकाद्वयं फलद्वयं यदा द्वयं शब्दस्य उपयोगं कुर्मः तदा लिङ्गभेदः न भवति ज्ञातः वा छात्र ಯಾವಾಗ ನಾವು ದ್ವಯಂ ಶಬ್ದದ ಉಪಯೋಗ ಮಾಡ್ತೀವಿ ಆವಾಗ ಲಿಂಗಭೇದ ಇರುವುದಿಲ್ಲ ವೃಕ್ಷದ್ವಯಂ ಸ್ಥಾಲಿಕಾದ್ವಯಂ ಫಲದ್ವಯಂ इति वक्तुं शक्यते न चेत् द्वौ वृक्षौ द्वे स्थालिके द्वे फले भवति अग्रे गच्छामः बालकाः कथं वदामः त्रयः बालकाः बालिकाः तिस्रः बालिकाः पुष्पाणि नपुंसकलिङ्गे त्रीणि पुष्पाणि तथैव त्रयः वृक्षाः बहुवचनं वृक्षः वृक्षो वृक्षाः तिस्रः स्थालिकाः त्रीणि फलानि त्रीणि सन्ति फलानि अतः त्रीणि फलानि भवन्ति अनन्तरं बालकाः सन्ति चत्वारः बालकाः चतस्रः बालिकाः चत्वारि पुष्पाणि अत्र बालिकाः स्त्रीलिङ्गम् अतः चतस्रः बालिकाः इति उपयोगं करणीयं चत्वारि बालिकाः इति न भवतः गृहे कति जनाः सन्ति इति वदति चेत् चत्वारः जनाः चत्वारि जनाः इति न भवन्ति कति पुष्पाणि चत्वारि पुष्पाणि तथैव चत्वारः वृक्षाः चतस्रः स्थालिकाः चत्वारि फलानि इति उपयोगं करणीयम् अनन्तरम् अत्र पश्यतु पञ्चबालकाः पञ्चबालिकाः पञ्चपुष्पाणि पञ्चनन्तरं पञ्चभेदः नास्ति पञ्च अनन्तरमपि भेदः नास्ति पञ्चवृक्षाः पञ्चस्थालिकाः पञ्चफलानि इति अत्र भेदः न भवति इतः परं षड्बालकाः षड्बालिकाः षड्पुष्पाणि भेदः न भवति ज्ञातः छात्र एवं संख्या यदा भवति एतत् संख्येयवाचकाः भवन्ति अग्रे पश्यामः इदानीं समयः ये च संख्याशब्दः समयं निर्दिशति ते समयवाचकाः भवन्ति अत्र कः समयः इदानीम् 1 2 3 जानन्ति न वा छात्राः इदानीं कः समयः पञ्चवादनं कः समयः पञ्चवादनम् इदानीं कः समयः छात्राः षड्वादनम् इदानीं सप्तवादनम् इदानीं कः समयः नववादनं सत्यम् इदानीम् अष्टवादनम् इदानीं कः समयः छात्राः दशवादनम् इदानीम् एकादशवादनम् इदानीं द्वादशवादनं कः समयः छात्राः पञ्चवादनं कः समयः पञ्चवादनम् इदानीं पश्यामः पश्यतु सपाद पञ्चवादनम् 5 कालु इति वदन्ति न वा कालु पाद इति वदन्ति सपाद पादेन सहित सपाद पञ्चवादनं कः समयः सपाद पञ्चवादनं कः समयः सपाद षड्वादनं कः समयः छात्राः सपाद षड्वादनम् इदानीं वदन्तु छात्राः सपाद अष्टवादनम् इदानीं सपाद सप्तवादनम् इदानीं कः समयः सपाद नववादनम् इदानीं सपाद एकादशवादनम् इदानीं कः समयः छात्रा इदानीं सपाद दशवादनम् उत्तमं सम्यक् उक्तवन्तः इदानीं कः समयः सपाद द्वादशवादनम् इदानीं सपाद पञ्चवादनम् अग्रे पश्यामः सार्ध पञ्चवादनम् अर्ध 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 भवति अतः सार्ध सः अर्ध सार्ध पञ्चवादनम् इदानीं कः समयः सार्ध षड्वादनम् इदानीं कः समयः वदतु सार्ध अष्टवादनम् इदानीं कः समयः छात्रा सार्ध नववादनम् इदानीं सार्ध एकादशवादनम् इदानीं कः समयः वदन्तु सार्ध दशवादनम्
इदानीं सार्धद्वादशवादनं भोजनं कुर्वन्ति न वा छात्राः? इदानीं कः समयः? सार्धपञ्चवादनम्। अग्रे गच्छामः। पादोन कः समयः? अष्टवादनम्। इदानीं कः समयः? पादोन सप्तवादनम्। इदानीं पादोन नववादनम्। इदानीं कः समयः छात्राः? पादोन एकादशवादनम्। पादोन दशवादनम्। पादोन कः समयः? द्वादशवादनम्। पादोन कः समयः? किं वदन्ति? 4:45 इति वदन्ति न वा? पादोन पञ्चवादनम्। इदानीं छात्र द्वितीयः पाठः भवतः पुस्तके अस्ति न वा? द्वितीयः पाठः स्वीकुर्वन्तु। द्वितीयपाठं किम् अस्ति? समयः, दिनचर्या, संख्या च। समयं पाठयन्ति, दिनचर्या, संख्या च। संख्यां वयं ज्ञातवन्तः, समयमपि ज्ञातवन्तः। अत्र एकः बालकः किं करोति, कस्मिन् समये किं करोति इति पश्यामः। पश्यामः वा छात्राः? मम नाम शङ्करः। शङ्करः वदति मम नाम शङ्करः। अहं प्रातः 6 वादने उत्तिष्ठामि। समयं पश्यतु छात्राः। 6 वादने उत्तिष्ठामि इति वदति। अनन्तरं सपाद 6 वादने दन्तधावनं करोति। कदा दन्तधावनं करोति? सपाद 6 वादने। ततः सूर्यनमस्कारं करोति। उत्तमः बालकः। सूर्यनमस्कारः। सूर्यनमस्कारेण स्वास्थ्यस्य रक्षणं भवति। आरोग्यं भास्करादिच्छेत् इति वचनं प्रसिद्धमस्ति। अतः प्रतिदिनं सूर्यनमस्कारं कुर्वन्तु छात्राः। सूर्यनमस्कारे 12 आसनानि भवन्ति। अत्र पश्यन्तु, 12 आसनानि भवन्ति। भवन्तः अपि अभ्यासं कुर्वन्तु, आरोग्यसम्पादनं कुर्वन्तु। अग्रे पश्यामः। 6:30 वादने स्नानं करोमि इति शङ्करः वदति। कदा स्नानं करोति? 6:30 वादने स्नानं करोति। अनन्तरं पाठं पठामि। शङ्करः 6:30 वादने स्नानं करोति, अनन्तरं पाठं पठति, गृहकार्यं करोमि। अनन्तरं गृहस्य कार्यं सः करोति। समयं पश्यतु छात्राः। 5:09 वादने अल्पाहारं स्वीकरोमि। शङ्करः वदति 5:09 वादने 5:09 वादने अल्पाहारं स्वीकरोमि इति कः वदति? शङ्करः वदति। 5:09 वादने विद्यालयं गच्छामि, तत्र पाठान् पठामि अहम् इति शङ्करः वदति। अतः 5:09 वादने कुत्र गच्छति? विद्यालयं गच्छति। तत्र गत्वा पाठान्, एकमेव पाठं न, संस्कृतं नाम हिन्दी, आङ्ग्लभाषा, गणितं, विज्ञानं, समाजशास्त्रं, सर्वान् पाठान् पठति। अतः तत्र पाठान् पठामि इति वदति। मध्याह्ने 12:30 वादने भोजनं करोमि। शालायां 12:30 वादने भोजनं करोमि इति शङ्करः वदति। इदानीं शाला नास्ति, सर्वे गृहे एव भोजनं कुर्वन्ति। सायङ्काले 4:30 वादने क्रीडाङ्गणे क्रीडामि। सायङ्काले क्रीडाङ्गणे क्रीडति शङ्करः। भिन्न क्रीडा, एकमेव क्रीडा न। पश्यतु, भिन्न क्रीडाः भवन्ति न वा? सायङ्काले 4:30 वादने क्रीडाङ्गणे क्रीडामि। 4:30 वादनतः 6 वादनपर्यन्तं सः क्रीडति। अनन्तरं सपाद 6 वादने विद्यालयतः गृहम् आगच्छामि। सपाद 6 वादने सः गृहम् आगच्छति। आगच्छामि, अहं गृहम् आगच्छामि इति शङ्करः वदति। रात्रौ सपाद 7 वादने भोजनं करोमि। गृहसदस्याः मिलित्वा, सर्वे मिलित्वा भोजनं कुर्वन्ति। रात्रौ सपाद 7 वादने एव सः भोजनं करोमि इति शङ्करः वदति। अनन्तरं 15:10 वादनपर्यन्तं
पाठान् पठामि पञ्चऊनदशवादनपर्यन्तं सः पाठं पठति पञ्चोनदशवादनपर्यन्तं सः पाठान् पठति उत्तमः बालकः न वा शङ्करः पाठान् एकमेव पाठं न पाठं पाठौ पाठान् रामशब्दं देवशब्दं जानन्ति न वा छात्राः देवः देवौ देवाः देवं देवौ देवान् तथैव पाठं पाठौ पाठान् अत्र अनेके पाठाः भवन्ति पाठान् पठामि इति वदति दशवादने शयनं करोमि शङ्करः दशवादने एव शयनं करोति प्रातःकाले शीघ्रम् उत्तिष्ठति सः इदानीं भवन्तः दृष्टवन्तः इदानीम् अभ्यासं कुर्मः के प्रश्नाः भवन्ति अभ्यासे इति पुस्तके अस्ति न वा पुस्तकं सर्वे पश्यन्तु अभ्यासे के प्रश्नाः भवन्ति इति वयम् अभ्यासं कुर्मः पश्यतु उदाहरणानुसारं समयम् अक्षरैः निर्दिशिता अत्र दत्तमस्ति सपाददशवादनं संख्या दत्तमस्ति न वा तत्र सपाददशवादनम् एकम् उदाहरणं दत्तं सपाददशवादनम् इति अनन्तरं भवन्तः पठन्तु छात्राः किं तद् 130 संस्कृते कथं वदन्ति 155 2 10 4 50 5 5 7 30 संस्कृते कथं वदन्ति प्रयत्नं कुर्वन्ति वा छात्राः पश्यामः सार्ध एकवादनं किं वदन्ति कथं वदन्ति सार्ध एकवादनं 155 किं वदन्ति पञ्चोन द्विवादनं द्विवादनं न अभवत् पञ्च ऊन अस्ति पञ्च ऊन द्विवादनं पञ्चोन द्विवादनं 210 कथं वदन्ति दशाधिकद्विवादनं दश अधिक द्विवादनम् अनन्तरं दशोन पञ्चवादनं पञ्चवादनं न अभवत् दश ऊन अस्ति 450 दश ऊन अस्ति दशोन पञ्चवादनम् अनन्तरं पञ्चाधिक पञ्चवादनं पञ्च अधिक अस्ति पञ्चाधिक पञ्चवादनम् इदानीं सार्ध सप्तवादनं ज्ञातः न वा समयः अग्रे गच्छामः अस्तु उदाहरणानुसारं वाक्यानि रचयेत अत्र सः इत्यस्ति उत्तिष्ठति कदा उत्तिष्ठति सार्धपञ्चवादने उत्तिष्ठति और उत्तिष्ठसि अथवा उत्तिष्ठामि किं लेखनीयं छात्र अत्र सा अस्ति सा समयं पश्यतु कथं वदति 6:45 न वा पादोन सप्तवादने वादनम् अभवत् सा स्नानं करोमि करोति कुर्वन्ति अहं कः समयः समयं पश्यन्तु छात्राः सपादसप्तवादनं समयः सपादसप्तवादनम् अहं गृहकार्यं करोमि कुर्मः त्वं युवां यूयं मध्यमपुरुष न वा त्वं सार्ध अष्टवादने अल्पाहारं स्वीकरोति स्वीकरोमि स्वीकरोषि किं लेखनीयं पश्यामः उत्तरं सः उत्तिष्ठति यदा त्वम् आगच्छति उत्तिष्ठसि अहम् आगच्छति उत्तिष्ठामि सः प्रथमपुरुषे उत्तिष्ठति उत्तिष्ठतः उत्तिष्ठन्ति अतः उत्तिष्ठति सा किं भवति स्नानं करोमि इति भवति वा सा करोति सा स्नानं करोति ज्ञातं वा अहं गृहकार्यं करोमि अहं सपादसप्तवादने गृहकार्यं करोमि अहं करोमि त्वं यदा आगच्छति स्वीकरोषि अल्पाहारं कदा स्वीकरोति त्वं कदा सार्ध अष्टवादने अल्पाहारं स्वीकरोषि त्वं स्वीकरोषि अग्रे पश्यामः भवान् यदा आगच्छति किं भवति विद्यालयं गच्छति गच्छामि गच्छन्ति
किं भवति पश्यामः। भवान् कदा सपादनववादने विद्यालयं गच्छति। भवान् भवान् भवति यदा आगच्छति प्रथमपुरुषस्य उपयोगः एव करणीयं। भवद्योगे न मध्यमः इति पाणिनेः सूत्रानुसारेण यदा त्वम् आगच्छति तदा मात्र मध्यमपुरुषस्य उपयोगम्। अनन्तरं भवान् भवति प्रथमपुरुषस्य उपयोगमेव करणीयं। भवति कदा भोजनं करोति, कदा 12:45 कथं वदति, पादोन एकवादने, पादोन एकवादने भोजनं करोति। यदा अहं भवति करोमि, वयं कुर्मः भवति। वयं किं भवति, खेलामः। यदा वयं भवति खेलामः, अहं खेलामि, आवां खेलावः, वयं खेलामः। कदा खेलामः, सपादचतुर्वादने खेलामः। बालाः बालाः सार्धषड्वादने किं भवति, गृहम् आगच्छन्ति, आगच्छामि, गच्छति। किं भवति छात्राः, बालाः बहुवचनमस्ति न वा, अतः गृहम् आगच्छन्ति, आगच्छति, आगच्छतः, आगच्छन्ति, अतः आगच्छन्ति। बालाः बहुवचनम्, अतः आगच्छन्ति। बालिकाः दशवादने किं शयनं करोति, कुर्मः, कुर्वन्ति। किं भवति छात्राः, बालिकाः अस्ति न वा, बालिकाः शयनं करोति भवति वा, नास्ति न वा। बालिकाः शयनं कुर्वन्ति, वयं कुर्मः। बालिका शयनं करोति, वयं शयनं कुर्मः। बालिकाः दशवादने शयनं कुर्वन्ति। बालिकाः बहुवचनम्, अतः करोति, कुरुतः, कुर्वन्ति, ततः रूपः भवति। रिक्तस्थानानि पूरयत। अत्र उत्तराणि सन्ति। 8, 2, 3, 7, 1, 4 इति उत्तराणि सन्ति। अत्र प्रश्नाः भवन्ति। ब्रह्मा नाम कति जनाः सन्ति, ब्रह्मा कति नेत्रे सन्ति, नेत्राणि, नेत्रे नेत्रे नेत्राणि इति वदामः। शिवस्य कति नेत्राणि सन्ति नाम दशरथस्य कति भार्याः, दशरथस्य कति पुत्राः, कति विभक्तयः, कति दिक्पालकाः, पश्यामः। हाँ, ब्रह्मा उत्तरं किम्, एकः ब्रह्मा। नेत्रे कति नेत्रे, 2 नेत्रे, 2 नेत्रे न वा सर्वेषां। दशरथस्य कति भार्याः छात्राः, कति भार्याः भवन्तः जानन्ति वा, कति भार्याः इति, 3 भार्याः। ताः काः, कौसल्या, सुमित्रा, कैकेयी इति 3 भार्याः सन्ति। आसन्, इदानीं न सन्ति न वा छात्राः। दशरथस्य कति पुत्राः, चिन्तयतु, वदन्तु, कति पुत्राः दशरथस्य, राम, भरत, अनन्तरं लक्ष्मण, शत्रुघ्न इति कति पुत्राः भवन्ति दशरथस्य, 4 पुत्राः। कति विभक्तयः सन्ति भवन्तः जानन्ति न वा, प्रथमा, द्वितीया, तृतीया, चतुर्थी, पञ्चमी, षष्ठी, सप्तमी इति 7 विभक्तयः भवन्ति। विभक्तयः 7 सन्ति, तद् सम्बोधन प्रथमविभक्ति भवति। दिक्पालकः, दिशा, कति दिक्पालकाः भवन्ति, एकमेव अवशिष्टम्, 8 दिक्पालकाः। कति दिक्पालकाः, 8 दिक्पालकाः। रिक्तस्थानानि पूरितानि न वा, उत्तमं छात्रा, अग्रे गच्छामः। संयोजयत, ಹೊಂದಿಸಿ ಬರೆಯಿರಿ इति अस्ति न वा कन्नडे, तदेव म्याच् करणीयम्। अत्र पश्यतु, 27, 15, 12, 7। अत्र वासरः, राशयः, नक्षत्राणि, तिथयः। वासरः इत्युक्ते किं छात्राः, वासरः भानुवासरः, सोमवासरः, मङ्गलवासरः, बुधवासरः, गुरुवासरः, शुक्रवासरः, शनिवासरः। कति वासरः सन्ति इदानीं नाम, वासरः ज्ञातः नाम 7 वासरः। राशयः, राशि इत्युक्ते इदानीं मासाः भवन्ति, इदानीं वदन्ति न, चैत्र, वैशाख, ज्येष्ठ, आषाढ, एते मासाः। राशयः भवन्ति,
मेष वृषभ मिथुन कर्कटक कन्या तुला वृश्चिक एते राशयः भवन्ति। राशय नक्षत्राणि नक्षत्राणि इत्युक्ते आकाशे नक्षत्राणि भवन्ति, परन्तु अस्माकं जन्मनक्षत्र इति भवति। जानन्ति वा छात्रा? अश्विनी भरणी कृत्तिका रोहिणी मृगशिरा आद्रा पुनर्वसु पुष्य आश्लेषा मघा हस्ता चित्रा स्वाति एवं नक्षत्राणि भवन्ति। ते कति सन्ति जानन्ति वा? इदानीं तदेव अहं वदामि, पश्यन्तु। तिथयः प्रतिपद द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी अष्टमी नवमी दशमी एकादशी द्वादशी त्रयोदशी चतुर्दशी पूर्णिमा अथवा अमावास्या एवं 15 तिथयः भवन्ति। पश्यामः उत्तरं 27 ते के कति नक्षत्राणि सन्ति? 27 नक्षत्राणि सन्ति इति उक्तं। 27 नक्षत्राणि 15 तिथयः उत्तमं 12 राशयः 7 वासरः। भवन्तः जानन्ति अद्य कः वासरः इति सर्वं? 7 वासराः सन्ति। अग्रे पश्यामः। पदानि अन्विष्य लिखत। अत्र बालकौ विद्यालयः मार्गाः फलानि इति सन्ति। बालकौ द्वौ नाम कथं लेखनीयम्? अत्र बालकौ अस्ति, अतः उत्तरं किं भवितव्यं छात्राः? द्वौ बालकौ। रामः रामौ नाम रामः रामौ रामाः। बालकौ इत्युक्ते द्विवचनम्, अतः एकं द्वे। द्वे शब्दस्य पुल्लिङ्ग किं भवति? द्वौ। अभ्यासं कृतं न वा छात्राः? द्वौ बालकौ। विद्यालयः एकवचने अस्ति, अतः एकः विद्यालयः। मार्गाः बहुवचनम्, अतः 3 मार्गाः। मार्गः पुल्लिङ्गमस्ति, अतः 3 मार्गाः। फलानि नपुंसकलिङ्गे अस्ति, अतः किं वक्तुं शक्यते? 4 फलानि। 4 न भवति, 4 फलानि। ज्ञातः न वा छात्र? 2 बालकौ, 1 विद्यालयः, 3 मार्गाः, 4 फलानि। पुनर्मननम्। इदानीं यद् अहं पाठं कृतवती तस्यैव उत्तरमस्ति। डैश् पुस्तकं रिक्तस्थानं भवन्तः विचिन्त्य गृहपाठे लिखतु, पुस्तके लिखतु। अहम् उत्तरं न वदामि छात्रा, भवन्तः चिन्तयित्वा विचिन्त्य स्वयं पुस्तके लिखतु। पुस्तकम् इति अस्ति, कति पुस्तकमस्ति? एकमेव न? लिखतु। किं लेखनीयं? बालकाः अस्ति, तत्र 3 सन्ति, अतः 3 वा 3 वा तिस्रवः चिन्तयतु। बालिकाः स्त्रीलिङ्गं। पुष्पे पुष्पद्वयमस्ति, अत्र कथं लेखनीयमिति स्वयं चिन्तयतु छात्र। अग्रे चित्रानुगुणं समयम् अक्षरैः लिखन्तु। समय कथं वक्तव्यं? 8:30। इदानीम् अभ्यासं कृतं न वा? 8:30, 10:10 सपाद 5 एतत् सर्वम् उत्तरं भवन्तः गृहपाठे पुस्तके लिखतु। नाम गृहपाठं पुस्तके लिखतु, अनन्तरं शालां गत्वा दर्शयन्तु छात्राः। शिक्षकाः अपि सन्तोषम् अनुभवन्ति। ज्ञातः वा? समापयामः पाठः। अस्तु, अहं मधुश्री अस्मि, चित्रकूटशालायां शिक्षिका अस्मि, नागदेवनहळ्ळि मध्ये अस्ति। अस्तु छात्राः, धन्यवादः।